सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महात्म्येयं विश्वात्मानं परायणं नारायणः परो ज्योतिरात्मा नारायणः परं ब्रह्मतत्त्वं नारायणः नारायणः परो ध्यानं नारायणः परं यच्च किञ्चित् जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्तनारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं चाप्यथोमुखम् अधो निष्ट्याविदस्त्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं मगधं सन्ददगुं शिलाभिस्तुलं पत्याघोषसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सत्त्वं प्रतिष्ठितं तस्य मध्ये मकानग्नर्विश्वार्चद्विश्वतोमुख स्वग्रभुग्विभजन् तिष्ठन्नाकारमजरः कवि तेत्यगोर्धमतश्चायैरस्मयस्तस्य सन्ददा सन्तापयति स्वं देहमापादतलमस्तक तस्य मध्ये वह्निशिख अणियोर्ध्वा व्यवस्थितः नीलतोयदमध्यस्ताद्विर्धुल्लेखे भवस्वर नीवारशोकवत्तन्नीपीतापहासत्कनोपम तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चन्द्रस्वक्षरः परमस्वरार हृदगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विममेरजागुंसियोपस्कभाय दुत्तरगुं सतस्तं विचक्रमाणस्त्रेधोरगायो विष्णोरिराडमसि विष्णोः पृष्ठमसि विष्णुस्ज्ञप्रेस्तो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वम् ॐ विष्णवे नारायणाय नमः ॐ शान्ति शान्ति शान्ति